नमस्कार. माझं नाव साईश कुलकर्णी. माझ्या आई वडिलांचं नाव ईशा कुलकर्णी आणि संदीप कुलकर्णी. मी कल्याण येथे राहतो. मी सौ मनीषा फडणीस यांच्याकडे भगवद्गीता शिकतो. माझ्या शाळेचे नाव केसी गांधी स्कूल, जिकडे मी आता इयत्ता 10वीत आहे. ओम श्री परमात्मने नमः. अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः. श्री अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तमः अधिभूतैः च किं प्रोक्त मदिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथे नेयोऽसि नियतात्मभिः. श्रीभगवानुवाच अक्षरं ब्रह्म परमो स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्ग कर्म संज्ञितः अधिभूतं च रो भावः पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहवृतांवर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावै याति नास्त्रस्त संशयम् ययौ वापि स्मरन् भावन् त्यजत्यन्ते कलेवरम् तन्तमेवैति कौन्तेय सदा तद्भाव भावितः तस्मात् सर्वेषु कालेषु मामनुस्मरेत् च मय्यर्पितमनो बुद्धिर्मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसां नामगामिना परमं पुरुषं दिव्यै याति पार्थानुचिन्तयन् कविं पुराणमनुशासितार मनोरणीयां समनुस्मरेद्यः सर्वस्वदातारमचिन्त्य रूप मादित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमतेति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्ये चरन्ति तत्ते पदौ संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोमैर्युध्य च मूर्ध्याधारात्मनः प्राण भासितो योगधारिणाम् ओमित्येकाक्षरं ब्रह्म व्याहरं नामनुस्मरन् यः प्रयाति तजन्देह स याति परमां गतिम् अनन्यचेतान् सततैः यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते मामुपेत्य पुनर्जन्म दुःखालयम शाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्त महर्यद्ब्रह्मणो विदुः रात्रियुगसहस्रान्ता देहो रात्रिविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवत्यः रागमे रात्रागमे प्रलीयन्ते तत्रैव अव्यक्तसैन्यके भूतग्रामस्य एवाय भूत्वा भूत्वा प्रलीयते रात्र्यागमेव शपार्थ प्रभवत्यः रागमे परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्ता सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्योक्तोऽक्षर इत्युक्तस्तमाहुः परमां गतिम् यं प्राप्य निवर्तन्ते तद्धा परमं मम पुरुषस्य परः पार्थ भक्त्या लभ्यस्य नन्यया यस्तान्तस्तानि भूतानि एम सर्वविदन्ततम् यत्र काले त्वनावृत्ति मन्ये मावृत्ति चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिः शुक्लश्चर्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनम् तत्र चान्द्रमसै ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गति हेते जगतश्शाश्वते मते एकया यात्यनावृत्ति मन्यया वर्तते पुनः दैते सुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येऽपि तत्सर्वमिदं विदित्वा योगी परम पुरुषमते
परिचाद्यम ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षरब्रह्मयोगो नामोऽष्टमोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीरस्तु। शुभं भवतु।